वेलकम टू ईपीजी पाठशाला। अहम बीवी वेंकटरमणः कर्नाटक संस्कृत विश्वविद्यालये सहाचार्यपदम् अलङ्कुर्वाणः अद्य भूषणसारग्रन्थं पाठयितुम् अत्र उपस्थितोऽस्मि। प्रिय छात्राः, मया पाठितेषु विगतेषु पाठेषु सर्वेपि छात्राः वैयाकरणभूषणसारे सुबर्थनिर्णयाख्ये प्रकरणे द्वितीया विभक्त्यर्थं तृतीया विभक्त्यर्थं च अधिकृत्य विस्तरेण अजानन्। इदानीं पाठेऽस्मिन् सप्तमी विभक्त्यर्थं पंचमी विभक्त्यर्थं च अधिकृत्य ज्ञास्यन्ति भवन्तः सर्वे। तत्र यद्यपि तृतीया निरूपणानन्तरं चतुर्थ्या खलु निरूपणं कार्यम् इति संशयः भवति समेषां, तथापि प्रकृते पाठे सप्तम्या एव निरूपणं क्रियते। तस्य किं कारणमिति कारणमपि विगतेषु पाठेषु भवतां समेषां स्पष्टमेवेति मन्ये। तथापि पुनरत्र संक्षेपेण निरूपयामि। भूषणसारग्रन्थकृता तावत् विभक्त्यर्थनिरूपणावसरे प्रथमादिक्रमेण विभक्त्यर्था निरूप्यन्ते इति न प्रतिज्ञा कृता, अपितु आश्रयोवधिरुद्देश्य सम्बन्धशक्तिरेव वा इति कारिकया प्रथमम् आश्रयार्थकविभक्तीनां निरूपणं कृतं। तत्र च द्वितीया तृतीया सप्तमीनाम् आश्रयार्थकत्वात् प्रथमं द्वितीया निरूपिता, तदनु तृतीया निरूपिता, तदनन्तरं सप्तमी निरूपिता, न तु चतुर्थी। चतुर्थ्याः आश्रयार्थकत्वाभावात्। अतः तेनैव क्रमेण अस्माभिरपि पाठाः पाठ्यन्ते इति गतेषु पाठेष्वेव स्पष्टीकृतत्वात् इदानीं तृतीयार्थनिरूपण अनन्तरं सप्तम्यर्थनिरूपणं क्रियते। प्रिय छात्राः, किम् अद्यतनपाठस्य मुख्यमुद्देश्यम् इति भवन्तः अवश्यं ज्ञातुमिच्छन्ति। शीर्षकं दृष्ट्वा तदनुसारेण तु प्रकृतपाठस्य सप्तम्यर्थनिरूपणं पञ्चम्यर्थनिरूपणं च मुख्यमुद्देश्यमिति स्पष्टमेव भवद्भिः ज्ञायते। किन्तु विशिष्य तदन्तर्गततया किं किं बुबोधयिषितमिति संक्षेपेणेकदा प्रस्तूयते। अत्र सप्तम्यर्थप्रतिपादकं सूत्रं तावत् सप्तम्या अधिकरणार्थकत्वं हि प्रतिपादयति, न तु आश्रयार्थकत्वम्। एवं सति सप्तम्या आश्रयोर्थः इति कथं ग्रन्थकृता प्रतिज्ञातम् इति संशयः स्यात्। तन्निवारणं सप्तम्या आश्रयार्थकत्वे कर्तृकर्मादिकारकाणामपि यत्किञ्चिदाश्रयत्वात् तेषां कुतो न अधिकरणत्वं, तद्वाचकेभ्यः शब्देभ्यः कुतो न सप्तमी इति संशयः स्यात्। तद्वारणं सप्तम्या त्रैविध्यप्रतिपादनम् इत्यपि अंशाः सप्तम्यर्थनिरूपणपरपाठस्य अस्य मुख्यानि उद्देश्यानि वर्तन्ते। अपि च पञ्चम्यर्थनिरूपणमप्यद्यतने पाठे क्रियतेति कृत्वा तन्निरूपणान्तर्गततया अपादाने पञ्चमी इति सूत्रबलात् पञ्चम्या अपादानार्थकत्वं हि प्रतीयते। तथा सति आश्रयोवधिरित्यादिकारिकया अवधिः पञ्चम्यर्थः इति कथं ग्रन्थकृता प्रतिपादितं सङ्गच्छते इति विचारः। ध्रुवस्य अपादानत्वे धावतो अश्वात् पततीत्यादि प्रयोगाणां संगमनम्, अपादानलक्षणघटकदळसार्थक्यं, वाक्यपदीयकारिकाणां विवरणं, परस्परान्मेषौ अपसरतः इति प्रयोगस्य उपपादनम्, अपादानस्य त्रैविध्यप्रतिपादनम् इत्यपि पाठस्यास्य मुख्यानि उद्देश्यानि वर्तन्ते। यानि उद्देश्यानि अद्यतनपाठे छात्रैः भवद्भिः अवगम्यन्ते। इदानीमेव अस्माभिः प्रतिज्ञातरीत्या सप्तम्यर्थः कः इति
सप्तम्यर्थः अधिकरणम् इति सूत्रकृता उक्ते सति आश्रयार्थकत्वं कथं ग्रन्थकृता प्रतिज्ञातम् इति तदन्तर्गततया कर्तृकर्मादीनाम् अधिकरणसंज्ञा स्याद्वा न वा इत्यादि विचारः इदानीं दृश्यते अस्माभिः। सप्तम्यधिकरणे च इति सूत्रेण सप्तम्या अधिकरणम् इत्यर्थो लभ्यते। तत् कथं ग्रन्थकृता आश्रयोर्थ इति प्रतिज्ञातम् इति चेत् आधारोऽधिकरणम् इति सूत्रान्तरेण आधारस्यैव अधिकरणमिति संज्ञा विहिता भगवता पाणिनिना। को नाम आधारः इति चेत् आधारश्च आश्रय एव। तस्मात् अधिकरणार्थे सप्तमी इत्युक्ते आश्रयार्थे सप्तमी इत्येव पर्यवस्यति। अतः ग्रन्थकृता सप्तम्या आश्रयोर्थ इति प्रतिज्ञातम्। एवञ्च सप्तम्या आश्रयः शक्योर्थः आश्रयत्वञ्च शक्यतावच्छेदकं तच्च अखण्डरूपम् इति विचारान्तरं प्रकृते अनुपयुक्तमिति स विचारोऽत्र न प्रस्तूयते। जागरूकतया शृण्वन्तु। सप्तम्या आश्रयः शक्योर्थः आश्रयत्वञ्च शक्यतावच्छेदकम्। अयमंशः विचारान्तरं तस्मादत्र न प्रस्तूयतेति न मया उच्यते। किन्तु आश्रयत्वं शक्यतावच्छेदकं तच्च अखण्डरूपमिति आश्रयत्वस्य अखण्डरूपत्वं ग्रन्थे उक्तमस्ति। तद् अतीव प्रकृते अनुपयुक्तमिति स विचारोऽत्र न प्रस्तूयते इति मात्रम् उक्तम्। सप्तम्या आश्रयार्थकत्वे कश्चन प्रश्नः अवश्यम् उदेति यत् कर्तृकर्मकरणानामपि अधिकरणमिति संज्ञा स्यात्, तथा च तद्वाचकेभ्योऽपि सप्तमी स्यादिति। अयि भो, सप्तम्या अधिकरणे सप्तम्यधिकरणे इति अधिकरणार्थे सप्तमी विहिता, तर्हि आधारोऽधिकरणमिति आधारस्य अधिकरणसंज्ञा उक्ता, तर्हि कथं कर्तृकर्मादीनाम् अधिकरणसंज्ञायाः प्रसङ्गः, कथं वा तद्वाचकेभ्यः सप्तमी प्रसङ्गः इति अवश्यं जिज्ञासितव्यं। तत्प्रतिपादयामि। पूर्वमेव द्वितीया तृतीयार्थनिरूपणसन्दर्भे कर्ता नाम धातूपात्तव्यापाराश्रयः, कर्म च धात्वर्थव्यापारजन्यफलाश्रयः, करणञ्च क्रियानिष्पत्तिप्राक्षणवृत्तिव्यापाराश्रयः इति निरूपितं भवता सर्वैः सम्यक् गृहीतञ्च। एवञ्चेत् कर्तुः व्यापाराश्रयत्वात्, कर्मणश्च फलाश्रयत्वात्, करणस्यापि अव्यवहितव्यापाराश्रयत्वात् त्रयाणाम् आधारत्वं स्पष्टमेव। आधारोऽधिकरणम् इति सूत्रेण आधारमात्रस्य अधिकरणसंज्ञाया विधानात् आधारभूतानां कर्त्रादीनामपि अधिकरणसंज्ञापत्तौ तद्वाचकेभ्यः सप्तमी विभक्तिः दुर्वारा स्यात्। गृहीतं खलु छात्राः? व्यापाराश्रयः कर्ता अर्थात् व्यापारस्य आधारभूतः कर्ता, फलाश्रयः कर्म अर्थात् फलस्य आधारभूतः कर्म। तर्हि आधारमात्रस्य अधिकरणसंज्ञायां कर्ता कर्म च आधारभूतावेवेति कृत्वा तत्रापि अधिकरणसंज्ञापत्तिः तद्वाचकेभ्यः सप्तमी विभक्तिः दुर्वारा स्यादिति एषा आपत्तिः इदानीम् आगता वर्तते। तत्परिहारः कथं कर्तव्यः इति चेत् अत्रोच्यते, यदि कर्तृकर्मादीनामपि अधिकरणसंज्ञीव स्यात् तदा व्यापाराश्रयस्य कर्ता इति संज्ञाविधानं, फलाश्रयस्य कर्म इति संज्ञाविधानं, फलाव्यवहितवर्तिव्यापाराश्रयस्य करणमिति संज्ञाविधानं च व्यर्थमेव स्यात्। यतोहि भवद्भिः कौमुदी पठनावसरे अवश्यमेकं सूत्रम् अधीतं स्यात्। इदानीं किञ्चित् स्मरन्तु। आकडारादेका संज्ञा इति। कडाराधिकारे विद्यमानस्य एकस्य एकैव संज्ञा ज्ञेया या परा अनवकाशा च इति कौमुद्यां दीक्षितैः प्रतिज्ञातमस्ति।
आकडारादेका संज्ञा इति नियमबलेन एकैव संज्ञा कर्तव्या। एवञ्च व्यापाराश्रयादीनामपि कर्त्रादीनां यत्किञ्चित् प्रति आश्रयत्वमस्त्येवेति कृत्वा यदि अधिकरणसंज्ञा क्रियेत तर्हि तेषां कर्त्रादिसंज्ञाः न कर्तव्या भवन्ति। यतो हि कर्तृसंज्ञायाः अधिकरणसंज्ञायाश्च आकडाराधिकारीयत्वात् तस्मिन् अधिकारे विद्यमानत्वात् एकस्य एकैव संज्ञा भवेत्। कर्तृसंज्ञा वा क्रियताम् अधिकरणसंज्ञा वा क्रियताम्। तर्हि अधिकरणसंज्ञायां कृतायां कर्तृसंज्ञा विधानमेव व्यर्थं स्यादिति कर्त्रादिसंज्ञा विधानं व्यर्थं मा भूदिति हेतोः व्यापाराश्रयस्य कर्तृसंज्ञा क्रियते, केवलम् आश्रयस्यैव अधिकरणमिति संज्ञा क्रियते। फलाश्रयस्य विशेषस्य कर्मसंज्ञा क्रियते, केवलम् आश्रयस्य अधिकरणमिति संज्ञा क्रियते। व्यापाराद्याश्रयाणां तु विशेषविहितत्वात् कर्तृकर्मादिसंज्ञा एव कर्तव्या इति न काप्यनुपपत्तिः। गृहीतं खलु छात्राः? इदानीं यथा आधारोऽधिकरणम् इति आश्रयस्य अधिकरणसंज्ञत्वे कर्तृकर्मादीनामपि अधिकरणसंज्ञा स्यादिति काचन आपत्तिः प्रदर्शिता, तुल्यया रीत्या आधारस्य अधिकरणत्वे इष्टस्थले अधिकरणसंज्ञैव न सिद्ध्येत्। भूतले कटे आस्ते, स्थाल्यां पचति तण्डुलम् इत्यादि स्थलेषु कटस्य स्थाल्याश्च अधिकरणत्वं तत्प्रयुक्तसप्तमी विभक्तिश्च इष्यते सर्वैरपि। किन्तु तत्र कटादिवाचकानां कटादिशब्दानाम् अधिकरणसंज्ञापि न स्यात्, तत्प्रयुक्तविभक्तिरपि न स्यात्। कुतो न स्यात् इति किञ्चित् विस्तरेण पश्यामः। समनन्तरोक्तरीत्या कर्तृकर्मादिसंज्ञाभिः अधिकरणसंज्ञायाः बाधे सति क्रियाश्रयस्य कर्तुः फलाश्रयस्य कर्मणश्च यदि अधिकरणसंज्ञा न स्यात् तर्हि अधिकरणसंज्ञायाः कुत्रावकाशः इति कश्चन आक्षेपः उदेति। इदानीं पुनरेकवारं संक्षेपेण कथयामि। इदानीमेव अस्माभिः कर्तृकर्मादिविषये अधिकरणसंज्ञायाः प्रसक्तौ कर्तृसंज्ञाविधानं व्यर्थं स्यादिति कृत्वा तत्र कर्तृसंज्ञैव कर्तव्या इत्युक्तं। तर्हि अधिकरणसंज्ञा कुत्र प्रवर्तते? यतो हि आधारोऽधिकरणम् इति सूत्रे कारके इति पदम् अधिक्रियते। तच्च पदं क्रियाजनकपरं, करोति क्रियां जनयतीति व्युत्पत्त्या कारकपदं क्रियाजनकपरम्। एवञ्च क्रियाया जनकम् आधारः अधिकरणसंज्ञं स्यात् इति सूत्रार्थः पर्यवस्यति। तत्र कस्य आधारः अधिकरणसंज्ञः स्यादिति आशङ्कायाम् उपस्थितत्वात् क्रियाया आधार एव अधिकरणम् इत्यर्थः फलति। तथा च क्रियाया एव आधारः अधिकरणमिति संज्ञां लभते इति सूत्रार्थः सम्पन्नः। अयमेव इष्टश्च सर्वेषाम्। एवञ्चेत् एतादृशसूत्रार्थस्वीकारे भूतले कटे आस्ते स्थाल्यां पचति तण्डुलम् इति प्रयोगो न सिद्ध्येत् इति आपत्तिः कुतो जायते इति चेत् भूतले कटे आस्ते स्थाल्यां पचति इति प्रयोगे कटादेः न क्रियाया आश्रयत्वम् अपितु कर्मणश्च आश्रयत्वं वर्तते। एवञ्च तत्र कटादेः क्रियाया आश्रयत्वाभावात् अधिकरणसंज्ञाया अप्राप्तौ कथं कटादिवाचका सप्तमी स्यात् इति आक्षेपः अत्र उदेति। गृहीतः खलु अयम् आक्षेपः? पुनरेकवारम् अनुवदामि। भूतले कटे आस्ते इत्यत्र आस्ते कः इति प्रश्ने देवदत्तः आस्ते इति भवद्भिः समाधीयते। स्थाल्यां पचति इत्युक्ते किं स्थाल्यां पच्यते इति प्रश्ने तण्डुलः पच्यते इति भवता समाधीयते। एवञ्चेत् तर्हि कटस्य स्थाल्याश्च किं प्रत्यधिकरणत्वमित्यायातं? देवदत्त
तण्डुल इति कर्मणि प्रति आधारत्वं सिद्धं। सूत्रं किं कथयति? क्रियाया यः आधारः वर्तते तत् अधिकरणकारकं तत्र सप्तमी कर्तव्या इति कथयति सूत्रं। तर्हि भूतले कटे आस्ते स्थाल्यां पचति तण्डुलम् इत्यत्र कट स्थाल्योः कर्तृकर्मणि प्रत्येव अधिकरणत्वमस्ति, न तु क्रियां प्रत्याश्रयत्वमिति कृत्वा तत्र अधिकरणसंज्ञा न सिद्ध्येत्, सप्तमी च न सिद्ध्येदित्ययम् आक्षेपः इदानीम् अवशिष्टः अस्ति। कथं सः परिहरणीयः? अत्रोच्यते कटादेः साक्षात् क्रियाश्रयत्वाभावेपि क्रियाश्रय कर्तुराश्रयत्वमस्ति, फलाश्रय कर्माश्रयत्वं वर्तते। एवञ्च साक्षात् क्रियाश्रयत्वाभावेपि कर्तृकर्मद्वारा परम्परया क्रियाश्रयत्वात् अधिकरणसंज्ञां कृत्वा सप्तमी उपपादनीया भवति। ननु सूत्रेण तावत् साक्षात् क्रियाश्रयस्यैव अधिकरणसंज्ञा विधीयते, परम्परा क्रियाश्रयस्य कटादेः अधिकरणसंज्ञायां किं मानमिति चेत् उच्यते आधारोऽधिकरणमिति सूत्रमेव हि अत्र प्रमाणं। तथा हि तेन सूत्रेण क्रियाश्रयस्य अधिकरणसंज्ञा विधीयते। क्रियाश्रयस्य च परत्वात् कर्तृसंज्ञा भवति, फलाश्रयस्य च कर्मसंज्ञा भवति। उभयत्रापि अधिकरणसंज्ञायां प्राप्तायां विशेषविहितत्वात् कर्तृसंज्ञा अधिकरणसंज्ञां बाधित्वा प्रवर्तते, कर्मसंज्ञाप्यधिकरणसंज्ञां बाधित्वा प्रवर्तते। तथा सत्यधिकरणसंज्ञा कुत्र स्यात्? अधिकरणसंज्ञायास्तु कुत्रापि अवकाशो न स्यात्। एवञ्च अधिकरणसंज्ञा तु कुत्रापि न प्रवर्तते इति निरवकाशा भूत्वा परम्परया क्रियाश्रये प्रवर्तते। अर्थात् साक्षात् क्रियाश्रये कर्तृसंज्ञा, परम्परया कर्तृद्वारा क्रियाश्रये अधिकरणसंज्ञा, साक्षात् फलाश्रये कर्मसंज्ञा, कर्मद्वारा कर्मणः आश्रये अधिकरणसंज्ञा प्रवर्तते इत्येषा व्यवस्था अवश्यं कल्पनीया भवति। नो चेत् एकस्यां संज्ञायां कृतायाम् अपरस्य तावत् अपरसंज्ञायास्तावत् वैयर्थ्यं दुर्वारमेव स्यात्। एवं चेत् कर्तृद्वारा क्रियाश्रयस्य अधिकरणसंज्ञा, कर्मद्वारा क्रियाश्रयस्य स्थाल्याः अधिकरणसंज्ञा सिद्ध्यतीति भूतले कटे आस्ते स्थाल्यां पचतीति प्रयोगाः सङ्गच्छन्ते। अनया रीत्या ग्रन्थकृता प्रसक्तानाम् आक्षेपाणां समाधानं कृतमस्ति। अत्र भवताम् एवं जिज्ञासा स्यात्, परम्परया क्रियाश्रयस्य, कर्तृद्वारा क्रियाश्रयस्य, कर्मद्वारा क्रियाश्रयस्य च अधिकरणसंज्ञा भवतु कर्तुं शक्यते इति या उक्तिः वर्तते ग्रन्थकृतः, सा किं स्वकपोलकल्पिता वा अथवा अत्र किञ्चित् प्रमाणमपि ज्येष्ठानां वृद्धानां सम्मतिरपि अस्ति वा इति भवतां जिज्ञासा स्यात्। अवश्यं वर्तते। उक्तार्थे वाक्यपदीयकारस्य संवादः अत्र वर्तते। उक्तञ्च वाक्यपदीयकारैः कर्तृकर्मव्यवहिताम् असाक्षाद्धारयत्क्रियाम् उपकुर्वत्क्रियासिद्धौ शास्त्रेऽधिकरणं स्मृतम् इति। पुनरेकवारं कारिकां पठामि। कर्तृकर्मव्यवहिताम् असाक्षाद्धारयत्क्रियाम् उपकुर्वत्क्रियासिद्धौ शास्त्रेऽधिकरणं स्मृतम् इति। कारिकायाश्च अयमर्थः यत् लोके द्रव्यगुणक्रियाविषयमधिकरणं, शास्त्रे कारकाधिकारात् क्रियाविषयमेव तत्। साक्षात् धात्वर्थव्यापारफलात्मकक्रियाश्रययोः कर्तृकर्मणोः ते संज्ञे बाधिके भवतः। ते संज्ञे नाम कर्तृसंज्ञा कर्मसंज्ञा च अधिकरणसंज्ञां प्रति बाधिके भवतः। अतः कारिकायां कर्तृकर्मव्यवहिताम् इत्युक्तं। साक्षात् आश्रये
तावत् कर्तृकर्मसंज्ञयोः प्रवर्तनात् अधिकरणसंज्ञा कर्तृकर्मव्यवहिताश्रये प्रवर्तते। तेन कर्तृद्वारा कर्मद्वारा क्रियाश्रये अधिकरणसंज्ञा प्रवर्तते इति ग्रन्थकृदुक्तार्थे एव अस्यापि पर्यवसानं जायते। आधारोऽधिकरणमिति सूत्रं कारकाधिकारे वर्तते, तथा च कारकम् आधारः अधिकरणसंज्ञं स्यादिति सूत्रार्थः पर्यवस्यति इति अस्मिन्नेव पाठे भवता श्रुतमपि च। किन्तु परम्परया क्रियाश्रयस्य कटादेः कथं क्रियाजनकत्वरूपकारकत्वम् इति शङ्का तु भवत्येव खलु भवतां। तस्मात् तां शङ्कां निवारयितुं वाक्यपदीयकारः आह वाक्यपदीये द्वितीयपङ्क्तौ उपकुर्वत् क्रियासिद्धौ शास्त्रेऽधिकरणं स्मृतम् इति। उपकुर्वत् यत्कारकमस्ति, कुत्र उपकुर्वत्? क्रियासिद्धौ उपकुर्वत् सत् यत्कारकमस्ति तत् शास्त्रे अधिकरणम् इति स्मृतम् इति। कथम् उपकारकत्वं? परम्परया क्रियाश्रयस्य कटादेः कथम् उपकारकत्वम् इति चेत्, कटे आस्ते स्थाल्यां पचतीत्यादौ अधृते कर्तृकर्मणि न क्रियां सम्पादयतः। यदि कर्तृभूतः घटः तत्र कर्ता देवदत्तः घटेन अधृतश्चेत् तर्हि कथं वा तत्र कर्ता तावत् क्रियां सम्पादयेत्? स्थाली तावत् तण्डुलं यदि न धरति चेत् तर्हि कथं वा तत्र क्रियां सम्पादयेत् कर्ता इति। अधृते कर्तृकर्मणि न क्रियां सम्पादयतः इति कृत्वा अधिकरणं क्रियाधारः तत्स्थां क्रियाम् उपकरोत्येव। एवं रीत्या परम्परया क्रियाश्रयस्यापि कटादेः कारकत्वस्याप्युपपादयितुं शक्यत्वात् तस्य अधिकरणसंज्ञायां न कापि क्षतिरिति। भूतले घटे आस्ते, स्थाल्यां पचति तण्डुलम् इत्यादि प्रयोगाः निर्बाधं सिद्ध्यन्ति। एतावता उक्तं यत् अधिकरणकारकमस्ति तत् त्रिविधं वर्तते। शास्त्रकारैः इदम् अधिकरणं कारकं त्रिविधमिति विभक्तमस्ति। एवं भूतम् अधिकरणकारकं त्रिविधमिति परिगण्यते। औपश्लेषिकं, वैषयिकम्, अभिव्यापकं चेति। कथमयं विभागः सम्पन्नः? को वा अर्थः एतेषां शब्दानाम् इति चेत्, औपश्लेषिकं नाम उपश्लेषो नाम संयोगादिसम्बन्धः। तत्कृतम् अधिकरणम् औपश्लेषिकम् इत्युच्यते। विषयतासम्बन्धकृतं यदधिकरणं तद् वैषयिकमित्युच्यते। व्याप्तिसम्बन्धकृतमधिकरणम् अभिव्यापकमित्युच्यते। एवञ्च सर्वत्र अधिकरणम् इति समानं चेदपि अधिकरणताप्रयोजकसम्बन्धभेदेन एतत् सर्वं भिद्यते। एकत्र अधिकरणतासम्पत्तौ संयोगादिसम्बन्धः नियामकः। संयोगादिसम्बन्धप्रयुक्तम् अधिकरणम् औपश्लेषिकमिति। अपरत्र अधिकरणतासम्पत्तये विषयतासम्बन्धः प्रयोजकः। तादृशम् अधिकरणं विषयतासम्बन्ध इति। अपरत्र तावत् अधिकरणतासम्पत्तौ प्रयोजकः सम्बन्धः व्याप्तिः, तच्च अभिव्यापकमित्यधिकरणम् इत्युच्यते। एकैकस्य उदाहरणानि पश्यामः। प्रथमम् औपश्लेषिकाधिकरणस्य उदाहरणं। यथा कटे शेते इत्यत्र कर्तृगतां शयनक्रियां प्रति घटस्य संयोगसम्बन्धं पुरस्कृत्य, यथा कटे शेते इत्यत्र कर्तृगतां शयनक्रियां प्रति घटस्य संयोगसम्बन्धं पुरस्कृत्य देवदत्तद्वारा तदाधारत्वात् अधिकरणत्वम्। इदं कर्तृद्वारक औपश्लेषिकमधिकरणम् इत्युच्यते। स्थाल्यां पचति इत्यत्र तु कर्मगतां पाकक्रियां प्रति स्थाल्याः संयोगसम्बन्धं पुरस्कृत्य तण्डुलद्वारा अधिकरणत्वम्। इदञ्च कर्मद्वारकौपश्लेषिकमधिकरणम् इत्युच्यते। वैषयिकस्य अधिकरणस्य उदाहरणं भवति मोक्षे इच्छा अस्तीति। तत्र अधिकरणस्य मोक्षस्य आधेयस्य इच्छायाश्च
विषयता संबंधः। इच्छायां विषयो मोक्षः, तस्मादिच्छा विषयता संबंधेन मोक्षे वर्तते इति प्रक्रियानुरोधेन विषयता संबंधकृतम् अधिकरणं हि मोक्षः। कर्तृभूतेच्छागतां सत्ताक्रियां प्रति मोक्षस्य विषयता संबंध पुरस्कारिणी इच्छाधारत्वात् अधिकरणत्वमिति सारः। तस्मात् तद्वाचका सप्तम्यपि उपपद्यते। अभिव्यापकाधिकरणस्य उदाहरणं भवति तिलेषु तैलमिति। तत्र हि तैलं तिलेषु एकत्र कोणे न तिष्ठति, अपि तु तैलं तिले यावन्तः अवयवाः वर्तन्ते तान् कृत्स्नावयवान् व्याप्य तिलेषु तिष्ठति तैलं। तस्मात् तैलगतसत्ताक्रियां प्रति तिलस्य व्याप्तिसम्बन्धं पुरस्कृत्य अधिकरणत्वात् भवति अभिव्यापकाधिकरणस्य उदाहरणमिदम्। एवञ्च एकैकस्य अधिकरणस्य उदाहरणानि भवता अद्य श्रुतानि। प्रिय छात्राः, एतावता सप्तम्यर्थ निरूपणम् इति शीर्षकं पुरस्कृत्य भूषणसारे ग्रन्थे यावान् भागः उपलब्धः तत्सर्वोऽपि भागः भवता श्रुतः। तावता नास्माभिः विरम्यते, यतोहि इतोपि किञ्चित् समयः अवशिष्टोऽस्ति इति कृत्वा पञ्चम्यर्थमपि पश्यामः। सप्तम्या सह पञ्चम्यर्थमपि अद्य वयं जानीमः। पञ्चम्यर्थः कः, केन सूत्रेण पञ्चम्यर्थः विहितः इत्यादिकम् एकैकशः पश्यामः इदानीम्। आश्रयोवधिरुद्देशः सम्बन्धः शक्तिरेव वा इति कारिकया विभक्त्यर्थाः ग्रन्थकृता प्रतिपादिताः। सा च कारिका सुबर्थं निर्णयपाठस्य आरम्भे एव भवता श्रुता। तत्र आश्रयो नाम कस्य कस्य अर्थः इत्यपि भवता ज्ञातः। द्वितीयायाः तृतीयायाः सप्तम्याश्च आश्रयः अर्थः इति पूर्वं प्रतिज्ञातत्वात् प्रथमतः आश्रयार्थकविभक्तीनां निरूपणं कृतम्। इदानीं तत्र द्वितीये पर्याये अवधिः इति अवधिः पञ्चम्यर्थः अवध्यर्थकविभक्तिनिरूपणम् इदानीम् अस्माभिः कर्तव्यम्। तेषु आश्रयाद्यर्थेषु आश्रयरूपः अर्थः द्वितीया तृतीया सप्तमीनां विभक्तीनां भवति। अवधिस्तु पञ्चम्यर्थो भवति, उद्देश्यस्तु चतुर्थ्यर्थो भवतीति सुबर्थनिर्णयाख्यस्य प्रकरणस्य पाठनारम्भे एव बोधितम्। एतावता पाठितेषु पाठेषु आश्रयरूपार्थविषये विस्तरेण ज्ञातञ्च सर्वैरपि। एवञ्च पूर्वोक्तकारिकया ज्ञातुं शक्यते यत् अवधिः पञ्चम्यर्थ इति। अत्र कश्चन आक्षेपः भवति कौमुदीम् अधीतवतां छात्राणां यत् अपादाने पञ्चमी इति सूत्रबलात् पञ्चम्याः अपादानार्थकत्वं खलु सिद्ध्यति, तत्कथं ग्रन्थकृता अवधिरित्यर्थः प्रतिपादितः इति चेत् श्रूयतां छात्राः। अपादाने पञ्चमी इति सूत्रेण अपादानार्थे पञ्चम्या विधानेपि किन्नाम अपादानम् इति प्रश्ने स्वयं सूत्रकृता उक्तमस्ति यत् ध्रुवमपाये अपादानम् इति ध्रुवमपाये अपादानम् इति सूत्रान्तरेण अपाये ध्रुवभूतस्य अपादानमिति संज्ञा विहिता वर्तते। तत्सूत्रस्य च अयमर्थः यत् अपायः अपायो नाम विश्लेषजनकः व्यापारः। विश्लेषः इत्यत्रापि अपायशब्दः प्रवृत्तः वर्तते। अपायो नाम विश्लेषः। तस्मिन् सति तादृशविश्लेषे सति द्वयोः व्यक्त्योर्मध्ये विभागे जाते सति यत् ध्रुवमस्ति, ध्रुवमित्यस्य कः अर्थः, प्रत्यासप्त्या तादृशव्यापारजन्य विश्लेषजनकव्यापारजन्य विभागाश्रययोर्मध्ये ध्रुवं स्थिरम् अवधिभूतं तदपादानं।
द्वयोः संयुक्तयोर्मध्ये अन्यतरस्य चलनाद्यत्र विभागो जायते तत्र तादृशचलन अनाश्रयभूतम् अर्थात् विभागजनकव्यापार अनाश्रयभूतं यत् तत् स्थिरं तच्चेह अवधित्वेन विवक्षितम् इति अवधिभूतमपादानसंज्ञकं भवति इति सूत्रार्थात् अवधेः पञ्चम्यर्थत्वं सिद्ध्यति इति ग्रन्थकर्ता तथा प्रतिज्ञातम् इति न कश्चित् सूत्रविरोधः ज्ञातं खलु छात्राः। अपादाने पञ्चमी इति विहितं चेदपि अपादानं नाम अवधिभूतमिति साक्षात् स्वयं सूत्रकर्ता ब्रवीति। तस्मात् ग्रन्थकर्ता अवधिः पञ्चम्यर्थः इति प्रतिज्ञातं न कोऽपि सूत्रविरोधः तत्र वर्तते। अस्तु, अपादानमेव अवधिश्चेत् सः अवधिरेव यदि पञ्चम्यर्थश्चेत् किमिदम् अपादानं नाम, किं तस्य लक्षणं? यथा विगतेषु पाठेषु किन्नाम कर्तृत्वमिति प्रश्ने धातूपात्तव्यापाराश्रयत्वम्, अनन्तरं किन्नाम कररत्व इति प्रश्ने क्रियाजन्यफलाश्रयत्वम् इति तत्तत्कारकविशेषस्य लक्षणानि उक्तानि। तुल्यया रीत्या प्रकृते किम् अपादानं नाम, किं तस्य लक्षणम् इति प्रश्ने तत्रोच्यते आपाततः सूत्रात् तावत् ध्रुवम् अपाये अपादानम् इति सूत्रात् विश्लेषे सति विभागे सति यत् स्थिरं ध्रुवम् अर्थात् क्रिया अनाश्रयं यद्वर्तते तत्तावत् अपादानम् इति लक्षणं सिद्ध्यति। एवञ्च सूत्रात् सिद्धमर्थमाश्रित्य लक्षणं वक्तव्यं चेत् विश्लेषे सति व्यापार अनाश्रयः यः वर्तते तदेव अपादानम् इत्युच्यते इति वक्तव्यं भवति। एवञ्च सूत्रात् सिद्धं लक्षणं किं भवति छात्राः? विश्लेषे सति अर्थात् विश्लेषे जाते सति व्यापार अनाश्रयः यद्वर्तते तदेव अपादानम् इति अपादानस्य लक्षणं प्रणेयं भवति। किन्तु एवमुक्तौ अतिव्याप्तिदोषग्रस्तमिदं लक्षणं भवति। कुत्र अतिव्याप्तिदोषग्रस्तं स्यात्? प्रयागात् काशीं गच्छति चैत्रः इति कश्चन प्रयोगः वर्तते। प्रयागात् काशीं गच्छति इति कथनेन चैत्रप्रयागयोर्मध्ये विभागः सम्पन्नः, तस्मात् विश्लेषः जातः वर्तते। एवं विश्लेषे जाते क्रियाश्रयः विभागजनकः काचन क्रिया वर्तते, गमनरूपा क्रिया, तदाश्रयः चैत्रः इति कृत्वा चैत्रस्य कर्तृत्वं, क्रिया विभागे जाते क्रिया अनाश्रयस्य अपादानत्वम् इति कथनात् प्रयागस्य क्रिया अनाश्रयत्वात् तस्य अपादानत्वं तत्प्रयुक्तपञ्चमी च सिद्ध्यति। तुल्यया रीत्या प्रयागस्य यथा क्रियानाश्रयत्वात् अपादानत्वं पञ्चमी उच्यते, तर्हि काश्या अपि क्रिया अनाश्रयत्वात् तज्जनक तत्र काश्या अपि क्रिया अनाश्रयत्वात् तत्राप्यपादानत्वं स्यात्, तत्प्रयुक्तपञ्चम्यपि स्यात्। तर्हि काशीं गच्छति चैत्रः इति प्रयोक्तव्ये प्रयागात् काश्या गच्छति इत्यनिष्टः प्रयोगः स्यात्। तस्मात् भवता किं कर्तव्यं? विभागे जाते सति केवलं क्रिया अनाश्रयस्य अपादानत्वम् इति सूत्रालब्धमर्थम् आश्रित्य तावन्मात्रं लक्षणं न प्रणेयं। तत्र किञ्चित् लक्षणं परिष्करणीयं भवति। किं परिष्करणीयं? विभागे जाते सति क्रिया अनाश्रयत्वे सति विभागाश्रयत्वम् इत्यपि दलं योजनीयम्। एवञ्च यत्र विभागो जातः तत्र केवलं क्रिया अनाश्रयस्य न अपादानत्वमुच्यते, अपि तु क्रिया अनाश्रयत्वे सति विभागाश्रयस्य अपादानत्वमुच्यते। प्रयागात् काशीं गच्छति चैत्रः इति प्रयोगे प्रयागः यथा क्रिया अनाश्रयः तथा काशी अपि क्रिया अनाश्रयश्चेदपि किन्तु चैत्रविभागयोर्मध्ये जातस्य विभागस्य आश्रयस्तावत् प्रयाग एव, न तु काशी। एवञ्च काश्यां क्रियानाश्रयत्वे दले सत्यपि विभागाश्रयत्वदलाभावात् तत्र अतिव्याप्तिः नास्ति इति अतिव्याप्तिः परिहर्तुं शक्यते। तदस्तु काश्यां प्रसक्त अतिव्याप्तिवारणाय विभागाश्रय
विभागाश्रयत्वम् इति दलं योजनीयं चेत् तावन्मात्रमेव अपादानत्वलक्षणं भवतु। विभागाश्रयः यत् तदेव अपादानं, सर्वत्र समन्वयो भवति। प्रयागात् काशीं गच्छति इत्यत्र प्रयागस्य विभागाश्रयत्वात् सिद्ध्यत्यपादानत्वम्। एवं वृक्षात् पर्णं पतति इत्यत्र वृक्षपर्णयोर्यः विभागो वर्तते तदाश्रयत्वात् वृक्षस्यापि अपादानत्वं सिद्ध्यति। एवं च विभागाश्रयत्वम् इति मात्रं भवतु लक्षणं। किमर्थं तत्र भवता क्रियानाश्रयत्वमिदलं योज्यते इति चेत् श्रूयताम्। विभागाश्रयत्व इति मात्रोक्तौ विभागस्य द्विष्ठत्वात् पर्णवृक्षयोर्मध्ये विभागः यथा वृक्षे वर्तते तथा पर्णेऽप्यस्ति। चैत्रप्रयागयोर्मध्ये जातः विभागः यथा प्रयागे वर्तते तथा चैत्रेऽपि वर्तते। एवञ्च काश्यां प्रयागात् काशीं गच्छति चैत्र इत्यत्र प्रयागात् काशीं गच्छति चैत्र इत्यत्र प्रयागे यथा अपादानत्वं तद्वत् चैत्रेऽपि स्यात्। वृक्षात् पर्णं पतति इत्यत्र यथा वृक्षे अपादानत्वं तद्वत् पर्णेऽपि स्यात्। अतः कर्तृसंज्ञके अपादानत्वपरिहाराय भवता क्रियानाश्रयत्वम् इति सप्त्यन्तमपि दलं योजनीयं भवति। तथा सप्त्यन्तदले योजिते प्रथमे प्रयोगे काशीं गच्छति चैत्र इत्यत्र चैत्रः कर्ता इति कृत्वा क्रियाश्रयः सः, क्रियाश्रयस्यैव कर्तृत्वं सिद्ध्यति। एवं वृक्षात् पर्णं पतति इत्यत्रापि पतनक्रियाश्रयः पर्णमिति कृत्वा क्रियानाश्रयत्वरूपसप्त्यन्तदलाभावात् तत्र अतिव्याप्तिः परिहर्तुं शक्यते। तस्मात् प्रयागे अपादानत्वमिव काश्यां प्रसक्तापादानत्ववारणाय विभागाश्रयत्वम् इति विशेष्यदलं, कर्तरि अतिव्याप्तिपरिहाराय सत्यन्तदलम् इति दलद्वयम् आवश्यकम्। एवञ्च अपादानस्य किं परिष्कृतं रूपम् इत्युक्ते क्रियानाश्रयत्वे सति विभागाश्रयत्वं हि अपादानत्वम् इति परिष्कृतं रूपम्। किम् एतावता अपादानलक्षणं सम्पन्नं निर्दुष्टमिति मन्यन्ते भवन्तः? नैव, एतावतापि न निस्तारः, इतोपि तल्लक्षणं परिष्करणीयं भवति। कुतः परिष्करणीयम्? एवमुक्ते सति धावतो अश्वात् पतति इत्यत्र अश्वस्य तावत् अपादानत्वं न सिद्ध्येत्। अयं प्रयोगस्तु साधु भवता लोकेऽपि प्रयुज्यते, धावतो अश्वात् पतति चैत्रः इति। कुतः अत्र अश्वस्य अपादानत्वं निसिद्ध्यति इत्युक्ते केवलम् अश्वात् पतति इति प्रयुक्तं चेत् सोऽयमन्यो विषयः। भवता कथं प्रयुक्तं? धावतो अश्वात् पतति इत्युक्तं। तर्हि अश्वचैत्रयोर्मध्ये कश्चन विभागः सम्पन्नः, तादृशविभागस्य आश्रयः अश्वः चैत्रश्च। एवञ्च विभागाश्रयत्वे सत्यपि अश्वे क्रियानाश्रयत्वरूपं दलं नास्ति। यतोहि अश्वः तत्र धावतो अश्वात् पतति इति कथनेन धावनरूपक्रियाश्रयः न तु क्रिया अनाश्रयः। एवञ्च क्रियानाश्रयस्य अश्वे क्रियानाश्रयत्वरूपदलाभावात् तत्र कथमिदं लक्षणं स्यात्? तस्मात् इदं लक्षणम् अपर्याप्तम्, इतोपि किञ्चित् परिष्करणीयं वर्तते। कथं परिष्करणीयम् इदं लक्षणम् इति चेत् सप्त्यन्तदलमिदस्ति क्रियानाश्रयत्वम् इति, तत्र क्रियायां किञ्चित् विशेषणं योजनीयम्। केवलं क्रियानाश्रयत्वे सति विभागाश्रयत्वमिति नास्ति लक्षणम्, अपि तु विश्लेषहेतुभूतक्रियानाश्रयत्वे सति विभागाश्रयत्वम् इति। धावतोऽश्वात् पतति इत्यत्र अश्वः अवश्यं धावनरूपक्रिया आश्रय एव इति तु सत्यं, किन्तु विश्लेषहेतुभूतक्रियां प्रत्याश्रयो वा न वा इति तु अत्र द्रष्टव्यम्। विश्लेषं प्रति हेतुभूता क्रिया इत्युक्ते न धावनक्रिया अपि तु पतनक्रिया वर्तते। यतः चैत्रः पतति तस्मात् अत्र विश्लेषः सम्पन्नः। एवञ्च विश्लेषहेतुभूता क्रिया पतनक्रिया,
तदाश्रयत्वं चैत्रस्य वर्तते तदनाश्रयत्वं तु अश्वस्य वर्तते इति कृत्वा अश्वे तावत् अपादानत्वं निर्बाधं सिद्ध्यति इत्ययं विशेषः अंशः अत्र लक्षणे योजनीयः। किं तावता निस्तारो भवति वा इत्युक्ते तावतापि न निस्तारः। यतोहि कुड्यात् पततो अश्वात् पतति इति कश्चन प्रयोगः प्रामाणिकः लोके अनुभवसिद्धश्च। कुड्यात् कश्चन अश्वः पतति तस्मादश्वात् अयं चैत्रः पचति इति। तत्र विश्लेषहेतुभूता क्रियानाम् उभयत्रापि पतनक्रियैव विश्लेषहेतुभूता क्रिया। एवञ्च विश्लेषहेतुभूता क्रिया तादृशक्रियां प्रत्यनाश्रयः इत्युक्ते अश्वः अनाश्रयो न भवति। यतोहि अश्वस्यापि कुड्यात् पतितत्वात् अश्वोऽपि विश्लेषहेतुभूतपतनक्रियाश्रयेव क्रिया अनाश्रयत्वं नास्ति इति कृत्वा तत्र कथम् अश्वस्य पादानत्वम् इति प्रश्नः पुनरवतिष्ठते। तस्मात् अत्र परिहाराय किं कर्तव्यं? सत्यन्तदले इतोप्येकं विशेषणं योज्यताम्। विश्लेषहेतुभूतक्रियानाश्रयत्वम् इत्यत्र विश्लेषे तदिति शब्दः योज्यताम्। तद्विश्लेषहेतुभूतक्रियानाश्रयत्वम् इति। एवं चेत् कथम् अपादानत्वं सिद्ध्यति अश्वस्य इत्युक्ते तद्विश्लेष शब्देन अश्वचैत्रयोर्मध्ये जातः विश्लेषः स्वीक्रियताम्। तादृशविश्लेषं प्रति हेतुभूता क्रिया चैत्रस्य पतनक्रिया तदाश्रयत्वं चैत्रस्य अनाश्रयत्वम् अश्वस्य वर्तते इति कृत्वा अश्वस्य अपादानत्वं सिद्ध्यति। यदि तद्विश्लेषशब्देन कुड्याश्वयोर्मध्ये यः विभागः सम्पन्नः सः यदि गृह्येत तर्हि का गतिः इत्युक्ते कुड्याश्वयोर्मध्ये जातः विभागः वर्तते तत्र तादृशविभागं प्रति हेतुभूता क्रिया अश्वपतनक्रिया तादृशक्रियां प्रत्याश्रयः अश्वः अनाश्रयत्वं तु कुड्यस्य वर्तते इति कृत्वा कुड्यस्याप्यपादानत्वं सिद्ध्यति। एवञ्च आहत्य किं निष्कृष्टं लक्षणमिति सम्पन्नं तद्विश्लेषहेतुभूतक्रियानाश्रयत्वे सति विभागाश्रयत्वं हि अपादानत्वम् इति अपादानस्य निष्कृष्टं लक्षणं पर्यवस्यति। प्रियछात्राः, एतावता अपादानस्य किं निष्कृष्टं लक्षणं भवेत् तद्घटकदलानां सार्थक्यं किं वर्तते इति भवता सम्यक् गृहीतमस्ति इत्यहं विश्वसिमि। इदं लक्षणम् एवमेव भवेत् अत्र च दलानि एतदर्थमेव योजितानि इति न नूतनोऽयं विषयः। उक्तार्थे भर्तृहरेः वाक्यपदीये संवादोऽपि वर्तते। तथा चोक्तं भर्तृहरिणा स्वकारिकायाम् अपाये यदुदासीनं चलं वा यदि वा चलं ध्रुवमेवा तदावेशात् तदपादानमुच्यते पततो ध्रुव एवाश्वो यस्मादश्वापतत्यसौ तस्याप्यश्वस्य पतने कुड्यादिध्रुवमुच्यते इति। अपाये विभागे सति यत् उदासीनम् अर्थात् अवधिभूतं तत् वास्तविकतया क्रिया अनाश्रयमित्येव नास्ति। चलं वा यदि वा चलं, चलं क्रियाश्रयोऽपि भवेत् अचलं क्रिया अनाश्रयोऽपि भवेत्, उभयस्यापि अपादानत्वं सिद्ध्यति। कथं? ध्रुवमेवा तदावेशात्। चलम् अचलम् उभयमपि ध्रुवमेव, यतोहि अतदावेशात् विश्लेषहेतु क्रियानाश्रयत्वात्। अश्वात् पतति इत्यत्र अश्वस्य धावनरूपक्रियाश्रयत्वेपि विश्लेषहेतुक्रियानाश्रयत्वं वर्तते एवेति कृत्वा अतदावेशात् विश्लेषहेतुक्रियानाश्रयत्वात् तदपादानमित्युच्यते। तदेव उदाहरणानि अन्यासु पंक्तिषु प्रतिपादितं भर्तृहरिणा। पततो ध्रुव एवाश्वो, अश्वः पततः ध्रुव एव, यतोहि कुतः तस्य ध्रुवत्वम् अवधित्वं कुतः इत्युक्ते यस्मादश्वात् पतत्यसौ, अश्वादपि अन्यः कश्चन पतति, तस्मात् तादृशपतनक्रियां प्रति अस्य ध्रुवत्वमस्ति।
पतनक्रियां प्रति तु कुड्यस्य ध्रुवत्वं वर्तते इति अन्तिमायां पंक्तौ निरूपयति। तस्याप्यश्वस्य पतने कुड्यादिध्रुवमुच्यते इति। अयं कारिका विवरणम् इतोप्यधिकतया विद्युत् ग्रन्थे ई कंटेंट इति उच्यते तत्र अस्ति। छात्रैः तत्र अवलोकितुं शक्यते। इदानीं पाठस्य समापनसमयः निकटमागतः इति कृत्वा अवशिष्टभागस्य सारं संगृह्य कथयामि। एवं यत् अपादानम् उक्तमस्ति तच्च अपादानं त्रिविधम् इति शास्त्रकृता निर्णीतमस्ति। कथं त्रिविधं, कथं त्रैविध्यम् अपादानस्य इत्युक्ते निर्दिष्टविषयम्, उपात्तविषयम्, अपेक्षितक्रियञ्चेति त्रिधा अपादानमुच्यते इति शास्त्रकारैः कश्चन विभागः तत्र कृतः वर्तते। निर्दिष्टविषयम् इत्यस्य कोऽर्थः इत्युक्ते अवधिः अपादानम् इति खलु एतावता भवता ज्ञातमस्ति। अवधिः इत्युक्ते कुत्र अयम् अवधिः स्यात्। अवधिर्नाम कुत्र अवधिः, क्रियां प्रत्यवधिः। कीदृशक्रियां प्रत्यवधिः इत्युक्ते विभागजनकक्रियां प्रत्ययम् अवधिः, तदेव अपादानम् इत्युच्यते। एवञ्च विभागरूपार्थस्य निरूपिका काचन क्रिया वर्तते, तादृशक्रियां प्रत्येव अयम् अवधिः इति भवितुमर्हति। सा च क्रिया यत्र निर्दिष्टा भवति, एवञ्च निर्दिष्टः विषयः यस्य अपादानस्य तदपादानं निर्दिष्टविषयम् इत्युच्यते। किमिदं निर्दिष्टः विषयः इत्यस्य कोऽर्थः? निर्दिष्टः धातुना शक्त्या बोधितः विषयः, धातुना शक्त्या बोधितः विषयः अर्थात् विभागनिरूपकार्थः या क्रिया सा यदि धातुना शक्त्या बोध्यते चेत् तादृशम् अपादानं निर्दिष्टविषयम् इत्युच्यते। यथा उदाहरणं पश्यामः, वृक्षात् पर्णं पतति। अत्र विभागं प्रति निरूपिका क्रिया पतनक्रिया, सा तावत् पत् धातुना साक्षात् शक्त्या बोधिता वर्तते। तस्मात् तादृशे स्थले विद्यमानम् अपादानं निर्दिष्टविषयम् इत्युच्यते। एवम् उपात्तविषयमित्यस्य कोऽर्थः इत्युक्ते यथा इदानीम् उक्तम् अवधिश्चेत् अवधिनिरूपिका काचन क्रिया अपेक्षते। सा क्रिया यदि धातुना शक्त्या न बोध्यते अपि तु लक्षणादिवृत्त्यन्तरेण बोध्यते चेत्, लक्षणादिवृत्त्या सा क्रिया उपात्ता चेत् तर्हि तदपादानम् उपात्तविषयम् इत्युच्यते। उपात्तः विषयः, उपात्तः लक्षणादिवृत्त्यन्तरेण उपात्तः विषयः विभागनिरूपिका क्रिया यस्य अपादानस्य तादृशमपादानम् उपात्तविषयम् इत्युच्यते। यथा उदाहरणाय वलाहकात् विद्योतते विद्युत् इति, वलाहकात् विद्योतते विद्युत् इति कश्चन प्रयोगः वर्तते। तत्र विद्योतते इत्यस्य कः अर्थः? विद्योतते इत्युक्ते प्रकाशते इति मात्रम् अर्थः। तर्हि प्रकाशते इत्युक्ते तत्र विभागस्य प्रसङ्गेव नास्ति। तर्हि विभागे उक्ते एव खलु तादृशविभागजनका एषा क्रिया, तां क्रियां प्रत्ययम् अवधिः, तस्मादस्य अपादानत्वमिति वक्तुं शक्यते। किन्तु तत्र विभागस्य प्रतीतिरेव नास्ति। एवञ्चेत् तर्हि वलाहकात् विद्योतते इति वलाहकात् इति पञ्चमी कथं वक्तुं शक्यते चेत् तत्र प्रकाशनार्थस्यापि द्युतदीप्तौ इति धातोः निस्सरणपूर्वक विद्योतने वृत्तिः लक्षणया स्वीक्रियते। वलाहक इति कश्चन समुदायः, तस्मात् समुदायात् मेघः निस्सृत्य प्रकाशते इत्यर्थः। निस्सरणं विभागजनकक्रिया, एवञ्च तत्र विभागनिरूपकः यः अर्थः विषयः वर्तते, क्रिया निस्सरणरूपा क्रिया, सा च धातुना न शक्त्या बोधिता किन्तु लक्षणया वृत्त्या उपात्ता वर्तते। तस्मात् उपात्तः विषयः
यस्य अपादानस्य तदपादानम् उपात्तविषयम् इति द्वितीयविधस्य अपादानस्य उदाहरणम्। तृतीयम् अपेक्षितक्रियं चेति। सा क्रिया अपेक्षिता क्रिया यस्य उपादानस्य। या कापि क्रिया तत्र वाक्ये नोपात्ता एव, किन्तु अस्माभिः सा क्रिया अपेक्ष्यते, अभ्याह्रियते। एवञ्च यत्र क्रिया अभ्याहृता अस्ति तादृशक्रिया तावत् तादृशम् अपादानं तत्र अपेक्षितक्रियम् इत्युच्यते। उदाहरणं पश्यन्तु। कश्चन पाटलीपुत्रकात् नगरात् आगच्छति। तत्र वयं पृच्छामः कुतो भवान् इति। सः कथयति पाटलीपुत्रकात् इति कथयति। पाटलीपुत्रकादिति मात्रोक्तौ पंचम्य अवधित्वं प्रतीयते, किन्तु अवधित्वनिरूपिका का क्रिया वर्तते? आगतास्मि, पाटलीपुत्रकात् आगतोऽस्मि इति आगमनक्रिया या वर्तते विभागजनिका अवधित्वनिरूपिका च, सा क्रिया वाक्ये नोपाप्ता किन्तु अस्माभिः स्वयम् अध्याह्रियते। तादृश अध्याहृतक्रियां प्रत्यवधिभूतमिदस्ति तत् अपेक्षितक्रियम् इत्युच्यते। एवम् अपादानं त्रिविधमस्ति। अपि च प्रियछात्राः, अत्र मध्ये इतोपि मया अंशद्वयं तत्र वक्तव्यमासीत्। वाक्यपदीयग्रन्थस्य अनुवादसमये परस्परान्मेषौ अपसरतः इति विशेषः कश्चन प्रयोगः इति प्रयोगविशेषः कथं सिद्ध्यति? एवं वृक्षात् स्पन्दते इति अकर्मकधातुसमभिव्याहारे वृक्षस्य अपादानत्वं कथं सिद्ध्यति इत्ययमंशः मया वक्तव्यः वस्तुतः, किन्तु समयाभावात् अद्यतनपाठः अत्र समाप्यते। तौ द्वौ अंशौ छात्रैः एतावता यत् बोधितं तद्बलेन सम्पादितया व्युत्पत्त्या विद्युद्ग्रन्थं वीक्ष्य अवबोधनीयं तद् अवश्यं भवता अवबुध्यते च ते विश्वस्य अद्यतनं पाठं सप्तम्यर्थनिरूपणं पञ्चम्यर्थनिरूपणम् इति अंशमधिकृत्य यः प्रवृत्तः पाठः तं पाठम् अद्यतनं समापयामि। नमस्काराः।